శ్రీమన్నారాయణ. జై శ్రీకృష్ణ, జై గోవింద. శ్రీమన్నారాయణంలోని 69వ దశకం రాసకేలి. కేశపాశధృతపించికా వితతి సంచలన్మకరకుండలం హారజాలవనమాలికాలలితమంగరాగఘనసౌరభం పీతచేలధృతకాంచికాంచితముదంచదంశుమణినూపురం రాసకేలి పరిభूषितं तव हि रूपमीश कलयामहे तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डलेऽद्धपरिमण्डले अन्तरासकलसुन्दरी युगळमिन्दिरारमणसञ्चरन् मञ्जुलां तदनुरासकेळिमयि कञ्जनाभसमुपादधाः वासुदेव तव भासमानमिह रासकेलिरससौरभं दूरतोऽपि खलु नारदागदितमाकलय्य कुतुकाकुला वेशभूषणविलासपेशलविलासिनी शतसमावृता नागतो युगपदागता वियतिवेगतोऽधसुरमण्डली वेणुनादकृततानदानकलगानरागगतियोजना लोभनीय मृदुपादपातकृतताळमेलनमनोहरं पाणिसङ्क्वणितकङ्कणं च मुहुरं सलम्भितकराम्बुजं श्रोणिबिम्बचलदम्बरं भजति रासकेलिरसडम्बरं श्रद्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तने धललिताङ्गहारलुलिताङ्गहारमणिभूषणे सम्मदेन कृतपुष्पवर्षमलमुन्मिषद्दिविशदाङ्कुलं चिन्मये त्वयि निलीयमानमिव सम्मुमोहसवधूकुलं स्विन्नसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमंसमवलम्बते स्म तव तान्ते भारमुकुले क्षणा काचिदाचलितकुन्तला नवपटीरसारघनसौरभं वञ्चनेन तव सञ्चुचुम्भभुजमञ्चितोरुपुलकाङ्कुरां कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलं पुण्यपोरनिधिरन्ववाप तव पोगचर्वितरसामृतम् इन्दिराविहृतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे त्वामवाप्य दधुरङ्गनः किमु न सम्मुधोन्मददशान्तरं गानमीश विरतं क्रमेण किल वाद्यमेळनमुपारतं ब्रह्मसम्मदरसाकुलः सदसि केवलं नृतुराङ्गनाः साविधन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे मोदसीं निभुवनं विलाप्य विहृतिं समाप्य च ततो विभो केलिसंवृतितनिर्मलाङ्गनवघर्मलेशसुभगात्मनां मन्मथासहनचेतसां पशुपयोषितां सुकृतचोदितः तावदा कलितमूर्तिराददिधमारवीरपरमोत्सवान् केलिभेदपरिलोलिताभिरतिलालिताभिरबलालिभिः स्वैरमीशननुसूरजापयसि चारुनामविहृतिं व्यथाः काननेऽपि च विसारि शीतलकिशोरमारुतमनोहरे सूनुसौरभमये विलेसितविलासिनी शतविमोहनम् कामिनीरिति हि यामिनीषु खलु कामनीयकनिधे भवान् पूर्णसम्मदरसार्णवं कमपि योगि गम्यमनुभावयन् ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन् भक्तलोकगमनीयरूपकमनीय कृष्ण परिपाहि मां भक्तलोकगमनीयरूपकमनीय कृष्ण परिपाहि मां भक्तलोकगमनीयरूपकमनीय कृष्ण परिपाहि माम्। ओम नमो नारायण, ओम नमो नारायण, ओम नमो नारायण।
హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. జై శ్రీకృష్ణ జై గోవింద. శ్రీమన్నారాయణంలోని రాసకేలి అను 69వ దశకం సమాప్తం. జై గోవింద. జై శ్రీకృష్ణ. జై శ్రీరామ్.